नमो नमः भगवतः करुणया पुनः श्रीकृष्णः स्मरणमार्गं समायाति। श्रीकृष्णः मुरारिः कथ्यते, मुरनाम राक्षसस्य निहन्ता सः। सः कुञ्जविहारी कथ्यते, कुञ्जे यः विहरणं करोति। सः प्रणतजनबन्धुः कथ्यते, प्रणतानां जनानां सः बन्धुः। ये प्रणतिं कुर्वन्ति तेषां कृते सः बन्धुत्वं निभालयति, प्रदर्शयति। सः माधवः अस्ति, लक्ष्म्याः स्वामी अस्ति, सुन्दरस्य स्वामी अस्ति, सुन्दरस्य आगारः अस्ति। मधुमथन मधु मथनाति इति, सः मधुमथन कथ्यते। वरेण्य सः पूज्यः वर्तते। सः केशवः कथ्यते, केशवः विस्तृतः शब्दः अर्थान्तरं विद्यते, परन्तु अहं केवलम् एकम् अर्थं कथयामि। सः केशवः कथ्यते, केशवः तस्य परमात्मनः पवित्रं नाम अस्ति। अत्र क इति जलादि अर्थे कृत्वा सब करणेन अर्थान्तरं भविष्यति, सौन्दर्यं हानि भविष्यति इति न कथयामि। करुणासिन्धुः सः, करुणया परिपूर्णः सिन्धुः, सागरः सः। सः ईदृशः करुणावान् अस्ति यत् कारुण्यस्य न्यूनता कदापि न दृश्यते। तस्य हृदये कारुण्यस्य भावः परिपूरितः अस्ति। सः वारं वारं भ्रमति स्म। सः कान्तः कथ्यते, सौन्दर्याणां वस्तूनां अधिग्रहणकारी। स स्वयं कान्तः अस्ति, तस्य गमनं भ्रमणं कान्तत्वं प्रदर्शयति। शतं शतं भ्रमराः यत्र गुञ्जन्ति कुञ्जे, तत्र सः अपि भ्रमति। वंशिध्वनेन वंशिध्वनिना गीतम् अपि गायति, यथा श्रुतं भवद्भिः। शं शरदधर सुधा मधुरध्वनि मुखरित मोहन वंशी। ईदृशं श्रीकृष्णः अस्ति, मोहन वंशिध्वनः श्रूयते। वंशिध्वनेन सुन्दरं शब्दं कृत्वा कुञ्जे मित्राणि आह्लादयति। सः एकाकी न गच्छति, मित्राणि अपि सः एव गच्छन्ति। एतादृशस्य श्रीकृष्णस्य दर्शनार्थं राधा प्रार्थयते। हे मधुसूदन, हे शान्त, हे कान्त, हे दुर्दमनीय, हे अपूर्वसुन्दर, भवान् यत्र कुत्रापि विद्यते अत्र कृपया आगत्य
दुर्लभदर्शनं कारयन्तु इति। भवन्तः दुर्लभदर्शनं कारयन्तु, भवतां दर्शनेन मनः शान्तं भविष्यति। प्रभुभक्तः प्रभुः आगच्छति, भक्तः आहूयते। प्रभुभक्तयोः सम्बन्धः अपूर्वः, तत्र लिङ्गं न दृश्यते, तस्य अन्ये गुणाः न दृश्यन्ते, तत्र भक्तिः एव दृश्यते। यत्र भक्तिः तत्र ईश्वरः, लिङ्गान्तरं न दृश्यते। किं लिङ्गम् एतत् न दृश्यते, पुरुषः अथवा स्त्री न दृश्यते, भोजनं न दृश्यते, स्नेहः श्रद्धा सर्वे गुणाः एव विचार्यन्ते। श्रीकृष्णे सर्वे गुणाः आसन्, अतः राधा नाम प्रार्थयिता या प्रार्थनां करोति, राधा नाम प्रार्थना, राधा स्वयं प्रार्थनां करोति, हे कृष्ण भवान् अत्र आगच्छ, कृपया दर्शनं देहि। गीतम् ईदृशमस्ति, गीतागोविन्दे लिखितमस्ति, ये हि मुरारे कुञ्जविहारे ये हि प्रणत जनबन्धो हे माधव मधुमथना वरेण्य केशव करुणासिन्धो वरेण्य केशव करुणासिन्धो राशनिकुञ्जे गुञ्जति नियतं राशनिकुञ्जे गुञ्जति नियतं भ्रमरशतं किल कान्त भ्रमरशतं किल कान्त ये हि निभृत पथपान्थ ये हि निभृत पथपान्थ ये हि निभृत पथपान्थ त्वामिह याचे दर्शनदानं त्वामिह याचे दर्शनदानं हे मधु सुदन शान्त हे मधु सुदन शान्त हे मधु सुदन शान्त हे मधु सुदन शान्त। अत्र कृष्णप्रेम्णः भव्या वर्णना दीयते, सुन्दरं वर्णनम् अत्र दीयते। यत्र राधा तत्र कृष्णः, राधा कृष्ण कृष्णयोः मध्ये अलौकिकः सम्बन्धः, यः सम्बन्धः भाषया वक्तुं वयं न पारयिष्यामः, भाषायाम् अमर्यादा भवेत्, तयोः सम्बन्धे अमर्यादा नासीत्, अलौकिकः स्नेहः आसीत् अस्ति अपि। अतः उभयोः प्रेम सर्वेभ्यः भक्तेभ्यः शान्तिं प्रयच्छतु, आनन्दं प्रयच्छतु, निःश्रेयसं प्रयच्छतु, हितं प्रयच्छतु, सुखं प्रयच्छतु, सर्वं प्रयच्छतु इति। नमो नमः।